गोत्राद्वस्य साई कुमार नामधेयस्य मीना कुमारी नाम्यः वसुनेड गोत्राद्वस्य एनं श्रीनिवास नामधेयस्य मंजुला नाम्यः यजाज गोत्राद्वस्य मेकलमल्लेश नामधेयस्य वसुनेड गोत्राद्वस्य उदय कुमार नामधेयस्य वसुनेड गोत्राद्वस्य नरेंद्र नामधेयस्य पुरीवाल गोत्राद्वस्य श्रीनिवास नामधेयस्य वरिष्ठ गोत्राद्वस्य अक्षय नामधेयस्य नदिचट्ल गोत्राद्वस्य रामेश्वरम सत्यनारायण नाम्यः मार्कण्डेय गोत्राद्वस्य नागभूषणम नामधेयस्य वसुनेड गोत्राद्वस्य वनपर्ति वेणुगोपाल नामधेयस्य श्रीलता नाम्यः वैनोल्ल गोत्राद्वस्य मल्लारेड्डी नामधेयस्य ज्योति नाम्यः कोलिबाग गोत्राद्वस्य श्यामलादेवी नाम्यः कावोरी सरला नाम्यः मधुकर नामधेयस्य मधुसूदन नाम्यः शिवगोत्राद्वस्य साईराम नाम्यः नागुल गोत्राद्वस्य रमेश बाबू नाम्यः कौंडिन्य गोत्राद्वस्य वसुप्रभु नामधेयस्य वसुनेड गोत्राद्वस्य श्रवंती नाम्यः दिनेश कुमार नाम्यः देवकोंड गोत्राद्वस्य विनय कुमार पुष्पा नाम्यः कोकोंड गोत्राद्वस्य विजयलक्ष्मी पुष्पा नाम्यः सह कुटुंबानाम् सौभाग्यमस्मै चित्राय दास्यं व्यपरेतना एवं वस्त्राणवे वसावसाधे जगोरक्षद्रावन्तवो हदर्गाः अवाजलगमोदानविष्पर्तेन मित्रावरुणाददेधे हिरण्यरोपस्व हिरण्यचन्द्रकपान्नपात्सेद हिरण्यवर्णः हिरण्ययात् परिजाने निषद्या हिरण्यजातदद्यन्नमस् पुष्पावते प्रसोवते फलमेरफलाहुता अश्वा इव हत्तरेर्वेरधः पार इष्णवः समस्ता पुष्पाणि समर्पयामि या फलनीर्या अफला पुष्पायाश्च पुष्पनेः बृहस्पतिप्रचोदास्तानो पञ्चस्वगोहदः गोपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति ఆంధ్రప్రదేశ్ తమిళనాడు తెలంగాణ అనేక రాష్ట్రాల నుంచి భక్తులు వచ్చి పెద్ద పండగ ఇది. ఈ పండగకి ప్రత్యేకంగా మన తెలంగాణ